िल कुबल स्थल दलवा जय जय भागवता जय जय भागवता देवा जय जय भागवता जय जय राधा कृष्ण कृष्णस्वूप जय जय भागवता देवा जय कृष्णा तरुणी चिस्तरा दया पालय दोदर भर तुसीधरा देवा जय जय भागवता जय जय भागवता देवा जय जय भागवता कृष्णस्वरूपा जय जय भागवता देवा जय जय भागवता गोवर्धनभरणा कृष्णा गोपीजन रमणा कोमणपल्लवसुन्दरचरण कोकिल मधुवचना देवा जय जय भागवता रणम् मे तव चरणयुगम् गुरुपवनपुरेता राधा कृष्ण चरणम् मे तव चरणयुगम् चरणम् मे तव चरणयुगम् देवि महेश्वरि पार्वती शङ्करि चरणम् मे तव चरणयुगम् ताम्बसदाशिव शम्भोजम् ुगम् हरिहरपुत्रा आश्रितवल्सर चरणं मे तव चरणयुगम् प्रस्मादप्रियनर हरिरूपाचरणं मे तव चरणयुगम् चरणं मे तव हरि हरिचरणं मे तव चरणयुगम् रनमा पार्वतीपतये हरहर महादेव जानकीकांत स्मरणम जय जय राम राम गोपिता जीवन स्मरणम गोविंदा गोविंदा काय नवाजामन से इंद्रिय रुवा पुध्यात्मनावा प्रगते स्वभावाद तरोमि यद्य सकलं वरस्मै नारायणाय इति समर्पयामि